श्रयतां प्रयान्ति। सर्वबाधा प्रशमनं त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्ये मस्मद्वैरिविनाशनं श्रीजगदम्बा जगदनी माता दुर्गादेव्यै नमो नमः। ॐ श्री दुर्गायै नमः। दुर्गाष्टोत्तरशतनाम स्तोत्रं महाश्रुवाच। शतनाम प्रवक्ष्यामि शृणुषु कमलानये यस्य प्रसादमात्रेण दुर्गा प्रीता भवेत् सतिः। ॐ सती साध्वी भवति प्रीता भवानी भवमोचनी आर्य दुर्गा जया चाद्या त्रिनेत्रा शूलधारिणीः। पिनाकाधारणे चित्रा चन्द्रघण्टमहातपा मनोबुद्धिरहङ्कारं चित्ता चित्तरूपा चिता चितिः। सर्वमन्त्रमयी सत्ता सत्यानन्दस्वरूपिणी भाविनी भव्य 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 सदा गतिः। शाम्भवी देवमाता च चिन्तारत्नप्रिया सदा। सर्वविद्यदक्षकन्या दक्षयज्ञविनाशिना अपरण्यकवर्णा च पाटला पाटलावती पटाम्बरी परिधानं कालमञ्जरी रञ्जिनी। अमीय विक्रमा क्रूरा सुन्दरी सुरसुन्दरी वनदुर्गा च मातङ्गी मन्ताङ्गमणिपूजिता। ब्रह्मी माहेश्वरी चन्द्री कौमारी श्री वैष्णवी तथा चामुण्डा चैव वाराही लक्ष्मी पुरुषाकृतिः। विमलोत्कर्षणी ज्ञानक्रिया नित्या च बुद्धिदा बहुला बहुला प्रेम सर्ववाहन वाहन। निशुम्भ शुम्भहरिणी महिषासुरमर्दिनी मधुकैटभहन्त्री च चण्डमण्डविनाशिनी सर्वसुरविनाशाय च सर्वदानवघातिनी। सर्वशास्त्रमयी सत्या सर्वस्त्रधारिणी ततः अनेकशस्त्रहस्ता च अनेकास्त्रस्य धारिणीः। कौमारी चैककन्या च कैशोरी युवती यतिः। अप्रौढा चैव प्रौढा च वृद्धमाता बलप्रदः। महोदरी मुक्तकेशी घोररूपमहाबला। अग्निज्वाला रौद्रमुखी कालरात्रि तपस्विनी। नारायणी भद्रकाली विष्णुमाया जलोदरी। शिवदूती कराली च अनन्ता परमेश्वरी। कात्यायनी च सावित्री प्रत्यक्ष ब्रह्मवादिनी। यैदं प्रपठे नित्यं दुर्गा नाम शताष्टकं नासाध्यं विदते देवी त्रिषु लोकेषु पार्वती। धनं धान्यं सुतं जाय हयं हस्तिनमेव च चतुर्वर्गतया चान्ति लभेन्मुक्ति च शाश्वतीम्।